देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकाचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकर्णैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्या गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीका चमूचारु श्रीहाराकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकर्णैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्या कारुण्या गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाया नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीका चमूचारु श्रीहारा कुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकर्णैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्या कारुण्या गुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं। कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां। दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः। धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां। प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे। त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते। सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये। शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके। दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीका चमूचारु श्रीहारा कुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकर्णैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्या कारुण्या गुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकाचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्या गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीका चमूचारु श्रीहाराकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकर्णैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्या कारुण्या गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये। शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके। दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीका चमूचारु श्रीहारकुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्याकारुण्यागुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं। कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां। दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः। धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां। प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे। त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते। सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये। शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके। दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीका चमूचारु श्रीहारकुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्याकारुण्यागुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं। कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां। दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः। धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां। प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे। त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते। सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये। शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके। दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीकाचमूचारु श्रीहारकुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्या गुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाया नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदं। पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तं पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभावांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीम्। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सकमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकाचमूचारु श्रीहाराकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्या कारुण्या गुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्भुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यैर्ब्राह्मणैः पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः।